ओम शांति शांति शांति। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम्। सर्वेभ्यः नमो नमः। अद्य सम्भाषणवर्गस्य 14 दिवसः अस्ति। सर्वेषां स्वागतम्। अद्य वयं भूतकालं पश्यामः द्रक्ष्यामः। भूतकालात् परं किं शब्दानां परिचयः अपि करिष्यामः। आदौ परिचयः, अनन्तरं भूतकालं पश्यामः। पश्यन्तु अत्र वदामि पठामि। अस्तु। खगाः। खगाः इत्युक्ते पक्षिणः। पक्षी मराठी मध्ये पक्षी इति वदामः। खगाः। शीघ्रं शीघ्रं पठामि। काकः, पिकः, कपोतः, कादम्बः, मयूरः, क्षीरपक्षी, हंसः, कुक्कुटः, कुक्कुटः, दार्वाघाटः, दार्वाघाटः, बकः, बकः, चटका, गृध्रः, गृध्रः, शुकः, मीनरङ्कः, मीनरङ्कः, उलूकः, उलूकः। एकवारं खगान् पुनः ध्यानेन पश्यामः। काकः, पिकः, कपोतः, कादम्बः, मयूरः, क्षीरपक्षी, हंसः, कुक्कुटः, दार्वाघाटः, बकः, चटका, गृध्रः, शुकः, मीनरङ्कः, उलूकः। उलूकः गुबर्ड। पश्यन्तु शरीर अवयवान् अपि एकवारं वदामि। शृण्वन्तु ध्यानेन। एतत् चित्राणि अहं गणे प्रेषयिष्यामि, चिन्ता मास्तु। वदनं, क्षिरः, कण्ठः, ललाटं, भ्रूः, पक्ष्म, नेत्रम्, एकं नेत्रं, नासिका, कनिनिका, कनीनिका, ओष्ठः, हे जे आपलं बुबुळ, कनीनिका, ओष्ठः, चिबुकं, दन्तः, एकः दन्तः, एका दन्ताः बहवः, मुखं, कर्णः, जिह्वा, कपालः, उरः, स्कन्धः, भुजः, हस्तः। एकवारं पुनः पश्यामः। शरीरावयवाः इत्युक्ते शरीर अवयवाः, शरीरस्य अवयवाः ते शरीरावयवाः। वदनं, क्षिरः, कण्ठः, ललाटं, भ्रूः, पक्ष्म, नेत्रं, नासिका, कनीनिका, ओष्ठः, चिबुकं, दन्तः, मुखं, कर्णः, जिह्वा, कपालः, उरः,
स्कन्धः भुजः हस्तः एते सर्वे अवयवाः इतोपि उदरं कटिः ऊरुः पृष्ठं पादः जानुः पादतलं चर्म रक्तं कपोलः अस्थि हृदयं यकृत् अन्त्रं श्वासकोशः मूत्रपिण्डः कूर्परः मणिबन्धः अंगुली एका अंगुली अंगुल्यः बहवः केशाः एकवारं पश्यामः अनन्तरं भूतकालं द्रष्टुं सज्जाः भवामः। उदरं कटिः कंबर ऊरुः पृष्ठं पाठ पादः जानु रस्व एव जानु पादतलं चर्म रक्तं कपोलः अस्थि हृदयं यकृत् लिवर लिवर यकृत् यकृत् मराठी भाषायामपि यकृत् एव अन्त्रं श्वासकोशः मूत्रपिण्डः कर्पूरः मणिबन्धः अंगुली केशाः अन्तिमं जन्तवः शीघ्रं शीघ्रं धेनुः वृषभः महिषी महिषी अजा बिडालः मूषकः शुनकः शशकः हरिणः गर्दभः चिक्रोडः वराहः अश्वः वानरः उष्ट्रः सिंहः व्याघ्रः गजः चित्रकः चिता चिता चित्ता चित्रकः भल्लुकः भल्लुकः शृगालः नकुलः मुंगुस नकुलः चित्रोष्ट्रः चित्रोष्ट्रः खड्गमृगः खड्गमृगः वृकः वृकः एतदेव अन्यम् अग्रे पश्यामः। इदानीं भूतकालं द्रक्ष्यामः। अत्र केचन कानिचन वाक्यानि सन्ति नास्ति आवश्यकता किन्तु एकवारं पश्यतु। भवतः नाम किं? भवान् किं करोति? भवान् किं खादति? भवती किं पठति? भवती रसं पिबति किम्? एतदपि भवितुम् अर्हति। भवती रसं पिबति किम्? भवान् किं भवितुम् इच्छति? तुम्हाला काय व्हायची इच्छा आहे? भवान् किं भवितुम् इच्छति? कुत्र? भवान् कुत्र वसति? भवती कुत्र गच्छति? सः कुत्र पठति? अहं भवन्तं पठितुं न पृच्छामि, क्षम्यतां। सः कुत्र कुत्र पठति? शृणोतु, शृण्वन्तु। सा कुत्र पाठयति? यदि कोऽपि किमपि वाक्यं न अवगच्छति तर्हि पृच्छतु। हिमालयः कुत्र अस्ति? उत्तरे अस्ति। देवः कुत्र कुत्र अस्ति? सर्वत्र अस्ति। कति छात्राः सन्ति? कति रूप्यकाणि सन्ति? कति दन्ताः सन्ति? कति पुस्तकानि सन्ति? कति द्वाराणि सन्ति? रावणस्य कति मुखानि? कदा? भवान् कदा उत्तिष्ठति? कदा अभ्यासं करोति? कदा अहम् आगच्छामि? भवती कदा पचति? कदा विद्यालयं गमिष्यामि? रामः कदा मेलिष्यति? भविष्यकाल। कुतः? भवान् कुतः आगतवान्? भवती कुतः अस्ति?
श्रीरामः कुतः अस्ति, जलं कुतः आनयामि, फलं कुतः पतति, नदी कुतः आगच्छति. सरलं सरलं सरलानि सरलानि वाक्यानि. कथं भवान् कथम् अस्ति, भवतः स्वास्थ्यं कथम् अस्ति, भवती कथं पठति, पाचिका कथं पाकं निर्माति, माता कथम् अस्ति, परीक्षा कथम् आसीत्, अस्ति वर्तमानकालः, आसीत् भूतकालः. किमर्थं भवन्तः किमर्थं संस्कृतं पठन्ति, किमर्थं पठन्ति, अनुत्तमः प्रश्नः. किमर्थं विद्यालयं न गतवान्, किमर्थम् अन्नम् आवश्यकं जीवनार्थं, चोरः किमर्थम् असत्यं वदति, स्वरक्षणार्थं, किमर्थं वृक्षाः फलन्ति, तेषां गुणधर्मः, किमर्थं वृक्षाः फलन्ति, किमर्थम् अस्माकं जीवनम् ईश्वर मोक्ष प्राप्त्यर्थम्, इतोपि आनन्दार्थम्. अस्तु, एतत् सर्वम् अस्माभिः दृष्टम्. अग्रे गच्छामः. भूतकाल. इदानीं सर्वे वदन्तु, सर्वे पठन्तु, सर्वे लिखन्तु, सर्वे जानन्तु. भूतकाल. भूतकाल इत्युक्ते लङ् लकार. संस्कृत मध्ये भूतकाल इत्युक्ते लङ् लकार, किन्तु लङ् लकारं वयं संभाषणे न योजयामः. किमर्थं, काठिन्यं भवति, काठिन्यं वर्तते. अतः लङ् लकार यद्यपि भूतकालः अस्ति, तर्हि अपि लङ् लकारस्य प्रयोगान् वयं न कुर्मः. लङ् लकार म्हणजे भूतकाळ, पण लङ् लकारामध्ये थोडंसं कन्फ्युजन होतं बोलण्यासाठी, म्हणून लङ् लकार वापरण्याच्या ऐवजी आपण तवतु प्रत्ययं नियोजयामः. तवतु प्रत्ययस्य अर्थः अपि लङ् लकार भूतकालः एव भवति. अस्तु, इति स्पष्टमस्ति यत् लङ् लकार अस्ति, किन्तु काठिन्यार्थं काठिन्यं भवति. अतः तवतु प्रत्ययं योजयामः. तवतु प्रत्ययः सरलः अस्ति. पश्यतु कथम्. शङ्कराचार्यः अस्ति प्रथमे चित्रे. शङ्कराचार्यः गीताभाष्यं लिखितवान्, लिखितवान्. व्यासः महाभारतं लिखितवान्. वाल्मीकिः रामायणं लिखितवान्. ज्ञानराजः ज्ञानेश्वरीं लिखितवान्. व्यासमहर्षिः ब्रह्मसूत्राणि लिखितवान्. कालिदासः काव्यानि लिखितवान्. विष्णुः पंचतंत्रं लिखितवान्. लिहिल भूतकाले. कथं प्रयोगः, इत्थं प्रयोगः करणीयः. लिखितवान्, लिखितवान्. तवतु प्रत्यय. इतोपि वक्तुम् इच्छति कः किं लिखितवान्, वदन्तु. कः? लोकमान्य टिळक गीतारहस्य लिखितवान्. गीतारहस्यं लिखितवान्. कर्म अस्ति, अतः द्वितीया विभक्ति. तिलकः कर्म रहस्यं लिखितवान्. उत्तमं. हा, वदन्तु कः किं लिखितवान्. रामदास स्वामी रामदासः दासबोधं लिखितवान्.
शंकराचार्यः प्रकरणग्रन्थान् लिखितवान्, ब्रह्मसूत्रभाष्यं लिखितवान्, स्तोत्राणि लिखितवान्। बोला बोला, वदन्तु वदन्तु, कः किं किं लिखितवान्? का किं किं लिखितवती? वदन्तु। आदौ लिखितवान्, वदन्तु वदन्तु। न ज्ञानेश्वरः पसायदानं लिखितवान्। ज्ञानेश्वरः पसायदानं लिखितवान्, हरिपाठं लिखितवान्, चाङ्गदेव पाषष्ठीं लिखितवान्, अनुभवामृतम् अपि लिखितवान्। उत्तमम्। अग्रे पश्यामः। संत चोरित तुकारामः संत तुकारामः गाथा लिखितवान्। गाथां लिखितवान्। गाथां लिखित कर्मः अस्ति, अतः सीता सीतां, गाथा गाथां। चोरितवान्, चोरयति चोरितवान्, चोरयति चोरितवान्। कृष्णः कृष्णः नवनीतं चोरितवान्, कृष्णः नवनीतं चोरितवान्। कः किं किं चोरितवान्? चौरः वा चोरः, सम्यक् एव। चौरः धनं चोरितवान्, चौरः वस्त्राणि चोरितवान्, चौरः सुवर्णानि आभूषणानि आभरणानि च चोरितवान्। वदन्तु, कः किं किं चोरितवान्? न बालकः फलं चोरितवान्। बालकः फलं चोरितवान्। हा, कृष्णः गोपीस्य हृदयं चोरितवान्। गोपीस्य न, गोपिकानाम् उत गोपिकानां गोपिकाः। रामस्य गोपिका स्त्रीलिङ्गं भवति, अतः सीतायाः गोपिकायाः। बहवः गोपिकाः, अतः गोपिकानां। कृष्णः गोपिकानां हृदयानि चोरितवान्। एकं हृदयं न, बहवः गोपिका, तेषां बहवः हृदयानि। अग्रे पश्यन्तु। चोरितवान् सम्यक् क्रियापदं नास्ति, अतः अस्तु। गतवान्, गच्छति गतवान्, गच्छति गतवान्। रामः वनं गतवान्, लक्ष्मणः वनं गतवान्। कृष्णः द्वारकां गतवान्, रावणः लङ्कां गतवान्। वदन्तु, कः कुत्र कुत्र गतवान्? शीघ्रं शीघ्रं। कोऽपि वदन्तु, कापि वदन्तु, वदतु वदतु। कः कुत्र गतवान्? माता आपणं गतवान्, बालकः विद्यालयं गतवान्। जनकः ज्ञानेश्वरः पैठणं गतवान्। ज्ञानेश्वरः पैठणं गतवान्, इदानीं पण्ढरपुरं गतवान्। अग्रे जनकः पाण्डवः कार्यालयं वने गतवान्। एकमेकं। पाण्डवः वनं गतवान्। पाण्डवाः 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 वनं गतवन्तः। गतवन्तः अनन्तरं पश्यामः। आदौ एकवचनमेव। युधिष्ठिरः वनं गतवान्। ओके। वनवासम्, ओके, अस्तु। हा, अंजलि भगिनी। जनकः कार्यालयं गतवान्। जनकः कार्यालयं गतवान्। अग्रे। हा, माता विपणं गतवान्। विपणिं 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 गतवान्। आपणं दुकान, विपणिं
बाजार. अग्रे लिखितम्. अर्जुनः वृन्दावनं हा. गतवान्. अर्जुनः कुत्र गतवान्? वृन्दावन. वृन्दावनं गतवान्. अस्तु, लिखितवान्. गणेशः महाभारतं लिखितवान्. व्यासः उक्तवान्, गणेशः श्रीगणेशः लिखितवान्. अग्रे स्वीकृतवान्. भरतः पादुकां स्वीकृतवान्. पुत्रः धनं स्वीकृतवान्. माता बालकं स्वीकृतवान्. पिता बालिकां स्वीकृतवान्. कः कः किं किं कं कं कां कां स्वीकृतवान्? एकम् एकं वाक्यं वदन्तु. वदन्तु. स्वीकृतवान्. अहं फलं स्वीकृतवान्. वदन्तु. अहं लेखनी स्वीकृतवान्. लेखनी कर्म अस्ति. हा, अहं लेखनीं स्वीकृतवान्. शृणोतु ध्यानेन. अहं कथं वाक्यानि वदामि. शृण्वन्तु. अहं लेखनीं स्वीकृतवान्. अग्रे अग्रे अग्रे. बालकः गणेशं नतवान्. स्वीकृतवान् चलति. स्वीकृतवानस्य वाक्यानि वदन्तु. अनन्तरं यानि वक्तुम् इच्छन्ति तानि वदन्तु. अहं चषकं स्वीकृतवान्. उत्तमं. चषकं स्वीकृतवान्. सम्यक् स्थापयतु. अग्रे. अहं बालकः स्वीकृतवान्. दोषः अस्ति. शुद्धि करोतु. अहं बालकः स्कूल बैग. अहं बालकः कथं भविष्यति? बालकः कर्ता अस्ति अत्र. न आम्, सम्यक् करोतु वाक्यम्. अग्रे अग्रे वदन्तु. तावत् सम्यक् करोतु. अग्रे. द्रौपदी पात्रं स्वीकृतवान्. द्रौपदी अक्षयपात्रं स्वीकृतवान्. उत्तमम्. हाँ, बोला. अहं नूतन शाटिकां स्वीकृतवान्. अहं नूतना शाटिकां स्वीकृतवान्. अथवा अहं नूतन शाटिकां स्वीकृतवान्. किन्तु भवती स्त्री अस्ति, अतः स्वीकृतवती. तदपि अग्रे पश्यामः. इदानीम् अहं स्वीकृतवान्. सम्यक्. नारदः तुलसीपत्रं स्वीकृतवान्. तुलसीपत्रं स्वीकृतवान्. नारदः तुलसीपत्रं स्वीकृतवान्. अस्तु, अग्रे पश्यन्तु. पूजितवान्. रामः शिवं पूजितवान्. कृष्णः सान्दीपनीं पूजितवान्. रामः वसिष्ठं पूजितवान्. वदतु कः कः कं कं कां कां पूजितवान्? रामकृष्णः शारदा देवीं पूजितवान्. कालीमातरं पूजितवान्. अग्रे वदन्तु. कः कः किं किं पूजितवान्? युधिष्ठिरः कृष्णं पूजितवान्. युधिष्ठिरः बहु सर्वदा कृष्णं पूजितवान्. अग्रे. ज्ञानेश्वरः निवृत्तीनाथ पूजितवान्. तुम्ही त्याला कर्म का करत नाही बरं? अडचण काय? अच्छा. तुकारामः पांडुरंगं पूजितवान्. 1 2 1 लक्षात ठेवा. विसरू नका. 1 2 1 कंपल्सरी. 1 2 1 कर्ता कर्म क्रियापद. ज्ञानेश्वरः पांडुरंगं पूजितवान्. उत्तमम्. ज्ञानेश्वरः निवृत्तीनाथं पूजितवान्. ज्ञानेश्वरः निवृत्तिनाथं पूजितवान्. उत्तमम्. शत्रुघ्नः रामस्य पादुकां पूजितवान्.
शत्रुघ्नः रामस्य पादुकां पूजितवान्। अस्तु, पश्यतु अग्रे इदानीं बालकः बालकः कृष्णः रामः कोऽपि तृतीयः पुरुषः। अस्तु, तृतीयः पुरुषः प्रथमः पुरुषः, तृतीय थर्ड पर्सन इन इंग्लिश। बालकः कृष्णः रामः अर्जुनः कोऽपि नाम, किमपि नाम, भवान् त्वम् अहं सर्वेषां कृते किमर्थं वयं लङ्लकारस्य स्थाने तव तु प्रत्ययं वदामि, एतदेव अत्र अस्ति कारणम्। एतदेव कारणं। पश्यतु, बालकः पठितवान्, बालकः पठितवान्, देवा, बालकः पठितवान्, त्वम् अपि पठितवान्, अहम् अपि पठितवान्। कर्ता कर्तृपदस्य परिवर्तनेन क्रियापदम् अत्र न परिवर्तति। कर्तापदस्य परिवर्तनेन अत्र क्रियापदस्य परिवर्तनं न भवति, अतः सरलं भूतकालं भवति। अतः सरलं भूतकालम्। अस्तु, पठन्तु, एकमेकं पठन्तु। अंजलि भगिनी। पठति पठितवान्, हाँ, खादति खादितवान्, क्रीडति क्रीडितवान्, पतति पतितवान्, नयति नीतवान्, हाँ, पिबति धनश्री भगिनी। पिबति पीतवान्, लिखति लिखितवान्, गच्छति गतवान्, मिलति मिलितवान्, हसति हसितवान्, अग्रे ददाति बीना भगिनी अस्ति? बीना भगिनी अस्ति? अग्रे बालराम दादा। ददाति दत्तवान्, पृच्छति पृष्टवान्, त्यजति त्यक्तवान्, स्मरति स्मृतवान्, करोमि कृतवान्। अग्रे संतोष महोदय अस्ति वा? आम् सर। आम्। शृणोमि श्रुतवान्, जानामि ज्ञातवान्, पश्यामि दृष्टवान्, पृच्छामि पृष्टवान्, उपविशामि उपविष्टवान्, उत्तिष्ठामि उत्थितवान्। अस्तु, इदानीम् एकमेकम् अत्र क्रियापदाः सन्ति, तान् उपयुज्य वाक्यानि वदन्तु। किमपि वाक्यम् एकवचने एव, बहुवचनम् अस्माभिः न दृष्टम् इतोपि। वदन्तु किमपि वाक्यं। पठितवान्, खादितवान्, नूतनाः क्रियापदाः सन्ति, तान् उपयोजयन्तु। आम्, शीघ्रम्। शरदः पुस्तकं भवतः मित्रं पठितवान्। शरदः पुस्तकं पठितवान्। अग्रे रितेशः फलं खादितवान्। रितेशः फलं खादितवान्। अन्ये जनाः अन्ये छात्राः पृष्टवान्, दत्तवान्, मिलितवान्, श्रुतवान्, ज्ञातवान्, पृष्टवान्, एतेषां क्रियापदान् उपयोजयन्तु। न सर, चिन्तयामि। समयं ददातु। अस्तु। अहं मधुरगीतं श्रुतवान्, अहं मधुरगीतं श्रुतवान्। उत्तमं, गायतु अपि। अग्रे
रामः राज्यं त्यक्तवान् रामः राज्यं त्यक्तवान्. वाव. अग्रे स्मृतवान्, उत्थितवान्. अहं संस्कृतं ज्ञातवान्. अहं संस्कृतं ज्ञातवान्. अत्र पुल्लिङ्गः वर्तते, अन्यथा ज्ञातवती. अग्रे पश्यामः. अग्रे हा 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 वदन्तु वदन्तु सर्वे वदन्तु. बालरामः कुत्र अस्ति? हा कुत्र अस्मि? क्षम्यताम्. किं किं श्रुतवान्? किं किम् अद्य किं किं दृष्टवान्? अद्य किं किं पीतवान्? इदानीं किं किं स्मृतवान्? काय काय आठवलं तुम्हाला? किं किं खादितवान्? कं कं मिलितवान्? सोपं. अहं गुरुपुरतः उत्थितवान् कदा उत्थितवान्? गुरूंच्या पुढे गुरुपुरतः. अत्र उत्थितवान् इत्युक्ते झोपेतून उठणे. ओके ओके सॉरी. उत्तिष्ठामि अपि अर्थः भवितुमर्हति. अस्तु. अहं गुरोः पुरतः, पुरतः षष्ठी विभक्ति, आचार्यस्य पुरतः उत्थितवान्. अग्रे बुद्धिः धावेत्. कक्षायां बुद्धिः धावेत्, न तु चलेत्, धावेत्. बालकः क्षीरं पीतवान्. बालकः क्षीरं पीतवान्. उत्तमम्. कर्णः कवचं दत्तवान्. कर्णः कवचं दत्तवान्. अग्रे अग्रे कति क्रियापदानि सन्ति? दुर्योधनः पतितवान्. अर्जुन भीमः हसितवान्. अहं सम्यक् नोट्स् कृतवान्. कृतवती. अहं सम्यक् Notes अभ्यासम् अभ्यासम् अध्ययनं कृतवान्. कृतवान्. लेखनम् लेखनं. लेखनं कृतवान्. अध्ययनस्य लेखनं कृतवती कृतवान्. अस्तु अग्रे. अहं सङ्गणकं दृष्टवान्. अहं सङ्गणकं दृष्टवान्. अद्य कति शब्दान् वयं दृष्टम्? अद्य कति शब्दान् वयं दृष्टवन्तः? तान् स्मरन्तु. शरीरावयवाः, खगाः. अस्तु अस्तु. उपविष्टवान्. कः कः कुत्र कुत्र उपविष्टवान्? अहम् आसन्दे उपविष्टवान्. पर्यंक खाट बेड. अहम पर्यंके उपविष्टवान्. अहम आसने उपविष्टवान्. अहम उद्याने उपविष्टवान्. उपविशामि बसने. अहं उत्पीठिकायाम् उपविष्टवान्. अहम उत्पीठिकायाम् उपविष्टवान्. आसने. आसने सर खुर्चीला काय म्हणतो आपण? काय म्हणतो? आसन्दः. आसन्दः आसन्दे. मध्ये. आसने. आसन्दे. आसन्दे. अस्तु पश्यन्तु. इदानीं स्त्री. ओके. दृष्टवान्, गतवान्, पठितवान्, लिखितवान् सर्वं पुल्लिङ्ग. अत्र प्रथमपुरुष, मध्यमपुरुष, उत्तमपुरुष इति भेदः नास्ति, किन्तु पुल्लिङ्ग स्त्रीलिङ्ग मध्ये भेदः अस्ति. पश्यतु. सीता सुवर्णहरिणम् इष्टवती. पुरुषः अस्ति चेत् इष्टवान्, स्त्री अस्ति चेत् इष्टवती. इष्टवती इच्छा केली. सीता सुवर्णहरिणम् इष्टवती. बालिका धावितवती. धावितवान् पुल्लिङ्ग, धावितवती स्त्रीलिङ्ग.
यशोदा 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 कृष्णं प्रति धावितवती कृष्णं प्रति धावितवती मीरा कृष्णार्थं गीतानि गीतवती सरलं वाक्यं भविष्यति मीरा गीतं गीतवती गीतवान् पुरुषः गीतवती स्त्रीलिङ्गम् राणी लक्ष्मीबाई युद्धं कृतवती राणी लक्ष्मीबाई युद्धं कृतवती इष्टवती इष्टवान् धावितवान् धावितवती गीतवान् गीतवती कृतवान् कृतवती पश्यन्तु बालिका अस्ति युवती अस्ति इतोपि अन्यः कोऽपि अन्या कापि संज्ञा भवति भवती अस्ति त्वम् अस्ति अहम् अस्ति कोऽपि पुरुषः भवति तर्हि अपि स्त्रीलिङ्गे समानमेव पुरुषभेदेन क्रियापदपरिवर्तनम् अत्र न भवति अत्र लिङ्गभेदेन क्रियापदपरिवर्तनं भवति पश्यतु कः पठिष्यति अंजलि भगिनी आरंभं करोतु शीघ्रं अहं संस्कृतं पठितवती अस्तु इदानीं कथं पठामि बालिका वा युवती स्वीकरोतु सर्वाणि क्रियापदानि वदन्तु अनन्तरं त्वं स्वीकरोतु सर्वाणि क्रियापदानि वदन्तु अनन्तरम् अहं स्वीकुर्वन्तु सर्वाणि पदानि वदन्तु बालिका पाठं पठितवती बालिका भवती इतोपि अन्या संज्ञा अपि योजयितुं शक्नोति चिन्ता नास्ति बालिका खादितवती बालिका खादितवती युवती क्रीडितवती अंजलि पतितवती नीतवती शीघ्रं बालिका नीतवती समयः नास्ति अग्रे धनश्री भगिनी पीतवती स्त्रीलिङ्गं शब्दं योजयतु बालिका दुग्धं पीतवती अस्तु पीतवती अग्रे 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 भगिनी धनश्री भगिनी अस्तु अग्रे बालरामः लिखितवती बालिका लिखितवती असं पण लिहितं ना अत्र कर्म अपि प्रयोजयतु कर्म अपि योजयतु बालिका लेखनीं न लेखनी अत्र साधना भवति साधने तृतीया बालिका निबन्धं लिखवती लिखितवती लिखितवान् लिखितवती पुल्लिङ्ग लिखितवती स्त्रीलिङ्ग बालराम दादा पुनः एकवारं त्वम् इदानीं त्वं योजयतु त्वं गतवान् गतवती शीघ्रं त्वं कुत्र दत्तवती त्वं कुत्र गतवती अग्रे पश्यतु कर्म अपि योजयतु कर्मणि एव दोषः भवति अतः कर्म अपि योजयतु सीता रामं मिलितवती सीता
रामं मिलितवती, सीता रामाला मिळाली. शीघ्रम. राधा कृष्णं मिलितवती उत्तमं. राधा कृष्णं मिलितवती. राधायाः सौभाग्यं. हा, हसितवती. अत्र कर्म न सम्भवति. हसितवती. वदन्तु शीघ्रं शीघ्रं. द्रौपदी दुर्योधनं हसितवती हा, द्रौपदी दुर्योधनं हसितवती. अग्रे. दुर्योधने हसितवती. हसति क्रियापदः सकर्मक नास्ति, अतः कर्मः अत्र न सम्भवति. द्रौपदी दुर्योधने हसितवती, दुर्योधनावर हसली. हसति अत्र अकर्मक क्रियापदः अस्ति. हा, अग्रे अग्रे. बालिका एका प्रश्नं पृष्टवती. बालिका एकं प्रश्नं. बालिका एकं प्रश्नं पृष्टवती. उत्तमम्. पण स्त्रीलिंग मग एका नाही ना. बालिका पृष्टवती. प्रश्नं किमर्थं पुल्लिंग न स्त्रीलिंग भविष्यति, स्त्रीलिंगं भविष्यति. स्त्रीलिंगे कुन्ती कृष्णं सदा स्मृतवती कुन्ती कृष्णं सदा सुखेषु दुःखेषु सदा स्मृतवती. उत्तमम्. अग्रे. समजला तर विचार अंजलिताई. कर्ता क्रियापद एव स्त्रीलिंगे भविष्यति. कर्म किमर्थं स्त्रीलिंगे आवश्यकं नास्ति आवश्यकता. शबरी माता फलम राम जसं रामं माता फलं ददवती. किमर्थं अगेन पुनः वदतु. शबरी माता फलं ददवती दत्तवती. दत्तवती. शबरी माता फलं दत्तवती. रामाय रामार्थं फलं दत्तवती. अग्रे. रामस्य कृते अस्माभिः दृष्टं. रामस्य कृते रामासाठी. अग्रे अग्रे अग्रे. मीरा विषं पीतवती मीरा पित्रा प्रेषितं विषम पीतवती. प्रेम का प्याला राजा जी ने भेजा एंड ऑल. हाँ, अग्रे. कुंती कर्णं त्यक्तवती. होय. कुंती कर्णं त्यक्तवती. सा कदा त्यक्तवती? सा कदा त्यक्तवती? न त्यक्तवती सा. पाण्यात सोडलं होतं कोणाला. आमां तथैव. अस्तु अस्तु अस्तु. हा, तत् सत्यमेव. हा, अस्तु. अग्रे. कति शब्दाः सन्ति? कति वाक्यानि भवितुम् अर्हति? वाक्यानि भवितुम् अर्हन्ति. वदन्तु. स्त्रीलिंग. पृष्टवती, दृष्टवती, ज्ञातवती. सीता आञ्जनेयं दृष्टवती. अशोकवाटिकायाम् आञ्जनेयं दृष्टवती. वदतु सीता रामस्य पृष्ठतः गतवती ओके. सीता रामस्य पृष्ठतः गतवती. पाठीमागून गेली. अस्तु. अग्रे. सुभद्रा अर्जुनं पुष्टवती. किमर्थं किमर्थमच म्हणतोय. एकवारं पुनः वदतु. सुभद्रा अर्जुनं पुष्टवती. हा, सुभद्रा अर्जुनं पृष्टवती. उत्तमम्. जननी पायसं कृतवती. जननी पायसं कृतवती. उत्तमम्. पार्वती महादेवं पृष्टवती
पार्वती महादेवं पृष्टवती उत्तमम् किं पृष्टवती ज्ञानं किं तस्य अधिकारी कः मोक्षः इत्युक्ते किम् अस्तु अग्रे वदन्तु वदन्तु अहं श्लोकं श्रुतवती अहं श्लोकं श्रुतवती उत्तमम् वदन्तु अहं संस्कृतं सम्यक् ज्ञातवती सम्यक् सम्यक् ज्ञातवती अहं संस्कृतं सम्यक् ज्ञातवती इतोपि सम्यक् जानातु बहु दूरमस्ति साध्यं बहु दूरमस्ति इतोपि वयं किञ्चित् ज्ञातवन्तः अग्रे अग्रे अहं चलचित्रं पश्यामि पश्यामि कुत्र गतवती भवती सॉरी हा। दृष्टवती दृष्टवती अहं दृष्टवती चलचित्रं दृष्टवती उत्तमं चलचित्रं सर्वे पश्यन्तु चलचित्रतः किमपि कुर्वन्तु तत्र उत्तमाः सन्देशाः सन्ति तान् सन्देशान् मनसि स्वीकृत्य जीवनं यापयन्तु अग्रे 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 हा एतावत् अस्तु अद्य वयं बहवः शब्दान् पठितवन्तः इतोपि भूतकालम् अपि पठितवन्तः एकं द्वे गीतं जानन्ति एव अस्तु त्वा प्रत्यय ल्यप् प्रत्यय इतोपि बिन्दून् श्वः पठिष्यामः किमपि कर्तुमिच्छति एकनिमिषं पश्यतु अतः अतः इत्युक्ते म्हणून अतः म्हणून पश्यन्तु यत्र कारणं प्रथमं दीयते ततः कारणात् अनन्तरं क्रिया प्रदर्श्यते तत्र अतः उपयोक्तुं शक्यते जिथे आधी कारण सांगितलं जातं आणि मग क्रिया तिथे अतः वापरायचे यत्र कारणं प्रथमं दीयते ततः क्रिया प्रदर्श्यते तत्र अतः पश्यन्तु अनन्तरं वाक्यानि वदन्तु वृष्टिः अस्ति अतः छत्रं धरामि छत्रं नयामि वृष्टिः अस्ति एतत् कारणम् अतः छत्रं धरामि एतत् कार्यं कारणं कार्यम् अन्या क्रिया पीनसः अस्ति अतः गुलिकां खादामि पीनसः सर्दी पीनसः अस्ति अतः गुलिकां खादामि कारणम् अनन्तरं तस्याः कृते क्रिया तस्य कृते क्रिया शैत्यम् अस्ति अतः स्वेदकं धरामि शैत्यम् अस्ति अतः स्वेदकं धरामि पश्यतु अवकाशः अस्ति अस्ति अहं योजयामि अवकाशः अतः भ्रमणार्थं गच्छामि अवकाशः अस्ति अतः भ्रमणार्थं गच्छामि शैत्यम् अतः स्वेदकम् अवकाशः अतः भ्रमणार्थम् क्षुधा अतः भोजनम्
क्षुधा अतः भोजनम, क्षुधा बुभुक्षा भोजनम, तृषा अतः जलम, तृषा अस्ति अतः जलम पिबामि, तृषा अस्ति अतः जलम पिबामि। वदन्तु एकमेकं वाक्यं। हा, षड्वाक्यानि एव इच्छामि। आम्। अतः परीक्षा समीपे अस्ति अतः अहं पठामि। परीक्षा समीपे अस्ति अतः पठामि। उत्तमं। परीक्षा अस्ति अतः पठामि। इतोपि सरलम्। अग्रे। एकादशी अस्ति अतः फलालं खादामि। हाँ, एकादशी अस्ति अतः फलानि खादामि। अग्रे। आम्। अद्य अवकाशः अस्ति अतः अहं गृहे अस्मि। अवकाशः अस्ति अतः गृहे अस्मि। अग्रे। बालरामः सन्तोषः। अनन्तरं विरमामः। अतः अतः वदन्तु। विद्युत् नास्ति अतः व्यजनं न चलति। विद्युत् नास्ति अतः व्यजनं न चलति। उत्तमम्। बालरामः एकं वाक्यं, सन्तोषः एकं वाक्यम्, अनन्तरं गच्छामः। सर कधी कधी पटकन क्लिक होतं, कधी कधी क्लिक होत नाही लवकर. अस्तु, बोलू एक. वदन्तु। अहं संस्कृतं ज्ञातुम् इच्छामि अतः प्रतिदिनम् अभ्यासं करोमि. आम्, उत्तमं वाक्यं। संस्कृतं ज्ञातुम् इच्छामि अतः प्रतिदिनं संस्कृतं पठामि। अस्तु। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः।